अथा अथातस्वरशास्त्राणां सर्वेषां वेदनिश्चयम् उच्चनी विशेषाद्धि स्वरान्यत्वं प्रवर्तते आर्चिकं गाथिकं चैव सामिकं च स्वरान्तरं कृतान्ते स्वरशास्त्राणां प्रयोक्तव्यं विशेषतः एकान्तरस्वरो हिक्षु गाथासु द्व्यन्तरस्वरः सामसूत्र्यन्तरं विद्यात् एतावत्स्वरतोऽन्तरम् रिक्सामयजुरङ्गानि ये यज्ञेषु प्रयुञ्जते अविज्ञानाद्धिशास्त्राणां तेषां भवति विस्वरः मन्त्रो हीनस्वरतो वर्णतो वा मिथ्याप्रयुक्तो न तमर्थमाः स वाग्वज्रो यजमानं हि नस्ति यथेन्द्रशत्रुस्वरतोपराधाद् प्रहीणस्वरवर्णाभ्यां यो वै मन्त्रः प्रयुज्यते यज्ञेषु यजमानस्य रिषत्या युः प्रजां पशून् उरःकण्ठशिरश्चैव स्थानानि त्रीणि वाङ्मये सवनान्याहुरेतानि साम्नश्चाप्यधरोत्तरे उर सप्तविचारम स्यात् तथा कंठस्तथा शिरः नत सप्तो रसि व्यक्तास्तथा प्राวจनो विधि कथक आलाप वृत्तेषु तैत्तिरिया वरकेषु च ऋग्वेदे सामवेदे च वक्तव्य प्रथम स्वरः ऋग्वेदस्त द्वितीये न तृतीये न च वर्तते उच्च मध्यम संघाद स्वरो तृतीयप्रथमकृष्टान् कुर्वन्त्याह्वरकास्वरान् द्वितीयाद्यांस्तु मन्द्रांस्तां स्तैत्तिरीयाश्चतुरस्वरान् प्रथमश्च द्वितीयश्च तृतीयोऽथ चतुर्थकः मन्द्रकृष्टो ह्यति स्मार एतान् कुर्वन्ति सामगाः द्वितीयप्रथमा वेतौ ताण्डिभाल्लवीनां स्वरौ तथा वेतौ स्वरौ वाजसनेयिनाम् एते विशेषतः प्रोक्ताः स्वरा वै सार्ववैदिकाः इत्येतच्चरितं सर्वं स्वराणां सार्ववैदिकम्